पास्तानामश्यज्ञस्यो न भवन्त यासां देवादिविगन्वन्ति भक्षय्यान्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयशोऽन्दन्ति शुक्रास्तावेदा सविष्णुरेव भवति सविष्णुरेव भवति एतत् यजुर्वेदशिरो योऽधीते सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्म एतदथर्वशिरो योऽधीते प्रातरधीयान रात्रिकृतं पापं नाशयति सायमधीयान दिवसकृतं पापं नान्दे तवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा सर्वैश्च पूर्वैराचार्यैः सकृदायास्तु मङ्गलम् पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यं यमहिमा अदाध्याय गुह्यपुरुषः पादो अधिपुरुषः सजातोऽत्यर्चत पश्चात् भूमिमधो विष्णोजित्तदनोजाये गोदाये नित्यमङ्गलम् श्रीनगर्यां महाभ्रियां दामरपर्वतने ददे श्रीन्द्रनीमलधाम्ने शिरगोपाय मङ्गलम् शेषो वा सैन्यनाथो वा श्रीवतिर्निर्धात्विकै चतुर्णाय महाप्राज्ञे भाष्यकाराय मङ्गलम् तुलामूलावतीर्णाय दोषिताकुलसूरये सौम्यजामाक्रमणये शेषान्द्रायास्तु मङ्गलम् मङ्गलासहस्रपरेर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सकृदायास्तु मङ्गलम् मासे सिते पक्षे रोहिण्याम् अष्टमी तिथौ वृषभे स्वाति नक्षत्रे चतुर्दश्यां शुभे दिने संध्याकालेन संयुक्ते समुद्भूतो नृकेसरी वृषभे स्वाति नक्षत्रे चतुर्दश्यां शुभे दिने संध्याकालेन संयुक्ते समुद्भूतो नृकेसरी हेतु विशाखायां पुरिकारिजं पाण्ड्यदेशे कलेरादौ सठारिं सैन्यपं भजे